श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च अञ्जनीसुनुं पवनात्मजं तं सुवर्णवर्णं कपिराजवन्द्यं रामप्रियं भक्तजनैकबन्धुं नमामि नित्यं हृदि भावयुक्तः रामस्य नाम्नि निरतं सदैव सीतापते पादसरोजभृङ्गं दीनार्तिनाशं रिपुसैन्यहन्तारं वन्दे हनुमन्तम् अनन्तवीर्यम् ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च सागरमुल्लङ्घ्य महाप्रभावात् दृष्ट्वा जनकात्मजमेकचित्तः रामस्य सन्देशमुवाच भक्त्या तं मारुतिं भक्तवरं नमामि लङ्कां समग्निं कृतवान् प्रतापी राक्षसवीरान् समरे निहत्य रामस्य कार्ये दृढनिश्चयात्मा वन्दे कपीन्द्रं विजयप्रदातारम् ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च सञ्जीवनी पर्वतमादधानः लक्ष्मणजीवं पुनरादधानः लोकत्रये कीर्तिमवापदीयां रामदूतं तं प्रणमामि नित्यं वज्राङ्गदेहं जितकालवेगं सिंहनिनादं भयहारिणं तं भक्तेषु नित्यं करुणार्द्रचित्तं वन्दे हनुमन्त ममोघशक्तिम् ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च रामाज्ञापालं विनयान्वितं तं सुग्रीवमित्रं विभीषणेशं धर्मस्य रक्षां सततं विधातुं समर्थमीशं कपिनायकं तं भूतप्रेतादिभयं विनाश रोगान् शेषानपि नाशयन्तं सौभाग्यदं सररसुखप्रदं तं मारुतिनन्दं शरणं व्रजामि ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च बलं च बुद्धिं च यशोऽथ विद्यां धैर्यं च भक्तिं च ददाति नित्यं यः
वन्दे कपीश्वरं तं यत्र रघुनाथकथा परता यत्र हरिनामसुधा प्रवाहः तत्र स्थितं भक्तजनैकपालं हनुमतं वन्दे नमो नमस्ते। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। दीनानाथ परिपालयन्तं संसारदुःखार्णनतारकं तं रामप्रसादप्रियमेकदेवं वन्देऽहं जनिसूनुं मनन्तरूपम्। न मयस्ति शक्तिर्न च मयस्ति भक्ति त्वमेव नाथो मम रामदूत करावलम्बं कुरु मे वरानं भवावन्दाहैर्न परिपाहि मत्यम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारिनन्द्रमुरभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। रामं स्वरामि रेते धामयुक्तः रामं भजामि प्रणमामि नित्यम्। रामस्य दूतं करुणैकसिन्धं हनुमतं वन्दे नहोरमहश्च। इदं स्वतं यः पृथिवीं कटाद्यं रामस्य दूतं करुणैकसिन्धुं हनुमतं वन्दे नहोरमहश्च। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। अञ्जनीसूनुं पवनात्मजं तं सुवर्णवर्णं कपिराजवन्द्यं रामप्रियं भक्तजनैकबन्धुं नमामि नित्यं हृदि भावयुक्तः। रामस्य नाम्नि निरतं सदैव सीतापते पादसरोजभृङ्गं दीनार्तिनाशं रिपुसैन्यहन्तारं वन्दे हनुमन्तम् अनन्तवीर्यम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। सागरमुल्लङ्घ्य महाप्रभावात् दृष्ट्वा जनकात्मजमेकचित्तः रामस्य सन्देशमुवाच भक्त्या तं मारुतिं भक्तवरं नमामि। लङ्कां समग्निं कृतवान् प्रतापी राक्षसवीरान् समरे निहत्य रामस्य कार्ये दृढनिश्चयात्मा वन्दे कपीन्द्रं विजयप्रदातारम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं
शक्तिम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। रामाज्ञापालं विनयान्वितं तं सुग्रीवमित्रं विभीषणेशं धर्मस्य रक्षां सततं विधातुं समर्थमीशं कपिनायकं तं भूतप्रेतादिभयं विनाश रोगान् शेषानपि नाशयन्तं सौभाग्यदं सररसुखप्रदं तं मारुतिनन्दं शरणं व्रजामि। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। बलं च बुद्धिं च यशोधविद्यां धैर्यं च भक्तिं च ददाति नित्यं यः स्मर्यते भक्तजनाय सदा तं रामदूतं वन्दे कपीश्वरं तं। यत्र रघुनाथकथा परता यत्र हरिनामसुधा प्रवाहः तत्र स्थितं भक्तजनैकपालं हनुमतं वन्दे नमो नमस्ते। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। दीनानाथ परिपालयन्तं संसारदुःखार्णनतारकं तं रामप्रसादप्रियमेकदेवं वन्देयं जनिसूनुं मनन्तरूपम्। न मयस्ति शक्तिर्न च मयस्ति भक्ति त्वमेव नाथो मम रामदूत करावलम्बं कुरु मे वरानं भवावन्दाहैर्न परिपाहि मत्यम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। रामं स्वरामि रेते धामयुक्तः रामं भजामि प्रणमामि नित्यं रामस्य दूतं करुणैकसिन्धं हनुमतं वन्दे नहोरमहश्च। इदं स्वतं यः पृथिवीं कटाद्यं भट् रामस्य दूतं करुणैकसिन्धुं हनुमतं वन्दे नहोरमहश्च। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। अञ्जनीसूनुं पवनात्मजं तं सुवर्णवर्णं कपिराजवन्द्यं रामप्रियं भक्तजनैकबन्धुं
पादसरोजभृङ्गम् दीनार्तिनाशं रिपुसैन्यहन्तारं वन्दे हनुमन्तम् अनन्तवीर्यम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। सागरमुल्लङ्घ्य महाप्रभावात् दृष्ट्वा जनकात्मजमेकचित्तः रामस्य सन्देशमुवाच भक्त्या तं मारुतिं भक्तवरं नमामि। लङ्कां समग्निं कृतवान् प्रतापी राक्षसवीरान् समरे निहत्य रामस्य कार्ये दृढनिश्चयात्मा वन्दे कपीन्द्रं विजयप्रदातारम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। सञ्जीवनी पर्वतमादधानः लक्ष्मणजीवं पुनरादधानः लोकत्रये कीर्तिमवापदीयान् रामदूतं तं प्रणमामि नित्यं। वज्राङ्गदेहं जितकालवेगं सिंहनिनादं भयहारिणं तं भक्तेषु नित्यं करुणार्द्रचित्तं वन्दे हनुमन्त ममोघशक्तिम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। रामाज्ञापालं विनयान्वितं तं सुग्रीवमित्रं विभीषणेशं धर्मस्य रक्षां सततं विधातुं समर्थमीशं कपिनायकं तं भूतप्रेतादिभयं विनाश रोगान् शेषानपि नाशयन्तं सौभाग्यदं सररसुखप्रदं तं मारुतिनन्दं शरणं व्रजामि। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। बलं च बुद्धिं च यशोधविद्यां धैर्यं च भक्तिं च ददाति नित्यं यः स्मर्यते भक्तजनाय सदा तं रामदूतं वन्दे कपीश्वरं तं। यत्र रघुनाथकथा परता यत्र हरिनामसुधा प्रवाहः तत्र स्थितं भक्तजनैकपालं हनुमतं वन्दे नमो नमस्ते। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारुतिनन्दनं प्रभुं भक्तार्तिहारं करुणावतारं हनुमतं
पाहि मत्यम्। ॐ श्रीरामदूतं शरणं प्रपद्ये महाबलं मारिनं प्रमुरभुं भक्तार्तिहारं करुणावतारं हनुमतं वन्दे पुनः पुनश्च। रामं स्वरामि रेते धामयुक्तः रामं भजामि प्रणमामि नित्यम्। रामस्य दूतं करुणैकसिन्धं हनुमतं वन्दे नहोरमहश्च। इदं स्वतं यः पृथिवीं कटाद्यभत् रामस्य दूतं करुणैकसिन्धुं हनुमतं वन्दे नहोरमहश्च।